ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टषष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ तत्र वयं सूत्रं पठितवन्तः नाभ्यस्ताच्छतुः इति। अस्य सूत्रस्य तत्र अर्थः अस्माभिः दृष्टः। यद् अभ्यस्तात् परस्य शतुः नुं न स्यात्, नाम नुमागमः न भवति इति। अयञ्च निषेधः उगिदचां सर्वनामस्थाने अधातोः इत्यनेन सूत्रेण प्राप्तस्य नुमः निषेधः अस्माभिः पठितः। तस्मात् ददत् इत्यादिषु दद इति एतावतः समुदायस्य प्रकृते अभ्यस्तसंज्ञा भवति। तस्मात् परतः यः शत्रुप्रत्ययः तस्य नुमागमः न भवति इति निषेधः जातः। ततश्च ददत्, ददद्, ददतौ, ददतः इत्यादीनि रूपाणि तत्र दृष्टानि। तदनन्तरम् अभ्यस्तसंज्ञाविधायकं सूत्रान्तरं प्रयोगान्तराणां सिद्ध्यर्थम् अस्माभिः पठितं जक्षित्यादयः षट् इति। तत्र तस्य अर्थः दृष्टः। षड्धातवः अन्ये जक्षितिश्च सप्तमः एतेभ्यः एते अभ्यस्तसंज्ञाः स्युः इति सूत्रस्य अर्थः अस्माभिः दृष्टः। जक्ष इत्यादयः जक्षभक्षण हसनयोः जागृनिद्राक्षये दरिद्रा दुर्गतौ चकासृदीप्तौ शासु अनुशिष्टौ दीधीं दीप्तिदेवनयोः वेवीं वेतिना तुल्ये एते सप्तधातवः पठिताः। एतेषाञ्च क्रमशः अस्माभिः जक्षत्, जक्षद्, जक्षतौ, जक्षतः, एवञ्च जाग्रत्, दरिद्रत्, शासत्, चकासत्, दीध्यत्, वेव्यत् इत्यादीनि रूपाणि साधितानि दृष्टानि च। दरिद्रत् इत्यत्र श्नाभ्यस्तयोरातः श्ना अभ्यस्तयोः आतः इति सूत्रेण आकारस्य लोपः दृष्टः। यच्च सूत्रम् अस्माभिः अग्रे पठिष्यते। सः आकारलोपः अन्विष्टः अथवा ज्ञातः। तदनन्तरं तत्र पकारान्ताः शब्दाः आरब्धाः। तकारान्तेषु एतावानेव विशेषः तत्र दृष्टः। पकारान्ताः शब्दाः तत्र दृष्टाः। पकारान्तेषु तत्र गुप् इति शब्दः अस्माभिः पठ्यमानः आसीत्। तत्र गुपुरक्षणे ऊदित् कश्चन धातुः, तस्मात् ऊदितः धातोः क्विपि सति गुप् इति रूपं लभ्यते। तस्य रूपाणां विषये अस्माभिः पठ्यमानं वर्तते। तत्र केवलस्य कुइवन्तस्य गुप् इति शब्दस्य सिद्धिरेव कृता। अस्य सर्वाणि रूपाणि तु साधनीयानि सन्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः च इत्थं पठिताः।
अथ पकारान्ताः निरूप्यन्ते गुबिति गुपूरक्षणे क्विप् गुपूरक्षणे इत्यस्मात् धातोः क्विप् आयादय आर्धधातुके वा इति वैकल्पिकत्वात् आय प्रत्ययो नेति भावः। नाम यस्मिन् पक्षे आय इति प्रत्ययः न भवति तस्मिन् पक्षे इदं प्रयुज्यते अथवा उच्यते इति। ततः तत्र रूपाणि साधनीयानि सन्ति। एतावान् विषयः गते पाठे अस्माकं क्रमे तत्र प्रवृत्तः। अयम् 68तमः पाठः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे 69तमः पाठः अथवा 69तमः पाठः आरब्धः भवति। 69तमः पाठो वा। अस्तु, व्याख्याता तु साक्षात् तृतीया विभक्तौ गुभ्याम् इति कथयति, परन्तु मूले पश्यामः। मूले किमुक्तं? गुप्, गुब्, गुपौ, गुपः। गुप् शब्दः वर्तते, तस्य तदेव जष्ट्वं भवति। पकारस्य स्थाने बकारः आगच्छति, किञ्च तस्य विकल्पेन चर्त्वं भवति। पक्षे चर्त्वयुक्तं रूपं गुप् इति तिष्ठति। जष्ट्वयुक्तं यत्र यत्र चर्त्वं न भवति तत्र तु जष्ट्वयुक्तं गुब् इत्येव तिष्ठति। गुप्, गुब् द्विवचने गुपौ, बहुवचने गुपः। एवमेव संबोधने अपि तत्र परिवर्तनं नास्ति। हे गुप्, हे गुब्, हे गुपौ, हे गुपः। द्वितीया गुपं, गुपौ, गुपः, एवं किल। तृतीया गुपा, टा प्रत्ययपरतः। गुभ्याम् इत्यादि इति कथयति मूले। व्याख्याता कथयति तत्र गुभ्याम् इति, नाम स्वादिषु इति पदत्वात् भ्यामादौ जष्ट्वम् इति भावः। स्वादिषु सर्वनामस्थाने इत्यनेन पदत्वं भवति। कस्य? गुप् इत्येतस्य। अतः तत्र जष्ट्वं भवति। जलान् जषन्ति इत्यनेन जष्ट्वं भवति। बकारस्य बकारः लभ्यते। चर्त्वं तु न भवति अत्र निमित्ताभावात्। यतोहि परतः खर अपेक्षितं, खर प्रत्याहारस्थः वर्णः अपेक्षितः, स च अत्र नास्ति। सम्यक्। अतः गुभ्याम् इति भवति। बहुवचने गुब्भिः। चतुर्थी गुपे, गुभ्यां, गुभ्यः। पञ्चमी गुपः, गुभ्यां, गुभ्यः। षष्ठी गुपः, गुपोः, गुपां। सप्तमी गुपि, गुपोः, गुप्सु। एवं रीत्या अत्र रूपाणि ज्ञेयानि। व्याख्याता कथयति इति पान्ताः, नाम पकारान्ताः शब्दाः सम्पन्नाः। अन्येपि पकारान्ताः यदि केचन दृश्यन्ते तेषामपि व्यवस्था एवमेव ज्ञातुं शक्यते। अत्र कस्यचित् नूतनस्य सूत्रस्य अपेक्षा न आपतिता इति अपि वयं पश्यन्तः स्मः एव। अग्रे कथयति अधुना अथ शकारान्ताः निरूप्यन्ते इति। शकारान्तानां निरूपणम् अधुना करोति ग्रन्थकारः। यतोहि कपय एवं खलु। तदनन्तरं प्रत्याहारसूत्रं किं? शशसर्। इदानीं कतिपयानि एव व्यञ्जनानि अथवा कतिपये एव वर्णाः अवशिष्टाः वर्तन्ते। हल् वर्णाः, यदन्ताः शब्दाः अस्माभिः अस्मिन् प्रकरणे साधनीयाः वर्तन्ते। तेषु अग्रिमः शकारान्तः इदानीं स्वीकृतः वर्तते ग्रन्थकारेण।
अथ शकारान्ता निरूप्यन्ते इति व्याख्याता कथयति। अग्रे कथयन्नस्ति। तादृशशब्दं व्युत्पादयितुमाह। नाम तादृश इति शकारान्तः कश्चन शब्दः, तस्य व्युत्पत्तिः कथं, नाम मूलतः सः शब्दः कथं सिद्ध्यति इति व्युत्पादयितुम् आह, नाम कथयति। किं कथयति पश्यामः। सूत्रमेव अग्रे अत्र उपादीयते अथवा पठ्यते। व्याख्याता तत्र इङ्गितं कुर्वन् अस्ति। त्यदादिषु, सूत्रं मूले अस्ति त्यदादिषु दृशो नालोचने कञ्च इति। सूत्रे त्यदादिषु इति एकं पदं, प्रथमं सप्तम्यन्तं पदं भवति। दृशः इति पञ्चम्यन्तं पदं भवति। अनालोचने इति तृतीयं पदं भवति, तत्र सप्तम्यन्तं पदं। कन् इति चतुर्थं पदं भवति, प्रथमान्तं। च इति अव्ययपदं भवति, पञ्चमं। त्यदादिषु दृशः अनालोचने कन् च। इति कन् इति न, प्रायः कञ् इत्येव अस्ति। कञ् ञ, कन् इति नास्ति। एवं खलु। पश्यामः, व्याख्याता अपि कथयति। यद्यपि कन् च इत्यत्र सन्धिकार्यं यदि कुर्मः, नकारस्य अनुस्वारः ततः परसवर्णत्वं, तदापि कञ् इति लभ्येत। परन्तु सूत्रार्थकरणसमये तर्हि कन् इति कथयेत्, परन्तु तथा न। कञ् इति एव उक्तवान्। पश्यन्, तत्र सूत्रार्थे यदि पश्यामः वयं, कञ् स्यात् इत्युक्तम्। अतः कञ् इति ङित् एव प्रत्ययः भवतु। अग्रे यदि कश्चन विशेषः स्यात् तर्हि द्रक्ष्यामः, भवतु। तत्र त्यद् आदिः येषां ते त्यदादयः। सम्यक्। त्यदादयः च के सन्ति, क्व सन्ति इति वयं जानीमः। सर्वादिषु त्यदादीनाम् अन्तर्भावः भवति। अतः ततश्च अनालोचने इत्यत्र विग्रहः कर्तव्यः। न आलोचनम्, अनालोचनं। तस्मिन् अनालोचने। सम्यक्। इति च सप्तम्यन्तं तत्र पदं द्रष्टव्यम्। समीचीनं। ततः व्याख्यातारं पश्यामः किं कथयति। चकारात् स्पृशो नुदुके क्विन् इत्यतः क्विन् अनुकृष्यते। कृतप्रकरणस्य इदं सूत्रं वर्तते। एवं खलु। किञ्च कृदतिङ् इति अधिकारः ज्ञापितः वर्तते ग्रन्थकारेण। नाम कृतः के वर्तन्ते इति पूर्वमस्माभिः पठितं वर्तते। तत्र अस्मिन्नेव प्रकरणे वा अथवा गतप्रकरणे वा अजन्ताधिकारे तत् सूत्रम् अस्माभिः पठितं वर्तते। युङ् युङ् इति शब्दनिरूपणवेलायाम्। एवं किल। किञ्च तत्र इदं सूत्रं पठितं खलु अस्माभिः। ऋत्विगदद्रिगस्रगदिगुष्णगञ्चुजुगुञ्चाञ्च इदं कृदधिकारस्थमेव सूत्रं वर्तते किल। अतः तत्र कृदतिङ् इति सूत्रं ज्ञापितं वर्तते। कृतः के भवन्ति अथवा कियान् भागः तत्र कृदधिकारे अन्तर्भवति अष्टाध्याय्याम् इति वयं सर्वं पठितवन्तः स्मः। अस्मिन् धातोः अधिकारे तिङ्भिन्नाः प्रत्ययाः कृतसंज्ञकाः भवन्ति। धातोः इत्यस्य च अधिकारः तृतीयाध्यायस्य प्रथमपादस्य 90तमात् सूत्रात् भवति आरब्धः।
एवं खलु। ततः वयमत्रापि पश्यन्तः स्मः, तृतीयाध्यायस्य द्वितीयपादस्य षष्टितमं सूत्रमिदं भवति। अतः प्रकृते तदेव स्पृशोनुदुगे क्विन् इत्यतः क्विन् इति कृतप्रत्ययः अनुवर्तते, अनुकृष्यते इति कथयति, नाम स्वीक्रियते। अस्तु, कथयति अनालोचनम् इह ज्ञानसामान्यं विवक्षितम् इति। एवं खलु, नाम सामान्यज्ञानम् अथवा ज्ञानसामान्यम् अनुभूतिविशेषः साक्षात् चक्षुषा यदृश्यते तन्न तद्विपरीतम् अनालोचनं। यतोहि ज्ञानं चक्षुषा एव भवति इति नास्ति, श्रोत्रियेणापि भवति, मनसापि भवति, श्रोत्रेण इन्द्रियेणापि भवति, मनसा अपि भवति, नासिकयापि भवति, त्वचा अपि भवति। सम्यक्। अतः अनालोचनं नाम तद् ज्ञानसामान्यम्, अचाक्षुषं वा ज्ञानम् इति इतोपि सारल्याय वक्तुं शक्यते। कथयति तदाह त्यदादिष्वित्यादिनः इत्यस्ति। एवं किल। तत्र सूत्रार्थः अस्ति मूले, त्यदादिषु उपपदेषु अज्ञानार्थात् दृशेर्धातोः, यतोहि दृशधातुः सूत्रे एव पठितः खलु। एवं खलु, नाम त्यदादयः अत्र उपपदभूताः अपेक्षिताः वर्तन्ते। उपपदसमासस्य विषयः अत्र अस्ति, यदुदाहरणं साधनीयमस्ति अस्माभिः। कथयति त्यदादिषु उपपदेषु अज्ञानार्थात् दृशेर्धातोः, नाम दृशधातुः यदा अज्ञानार्थः प्रयुज्यते, त्यदादिषु उपपदेषु अज्ञानार्थात्, नाम अत्र अनालोचन इति शब्दात् अज्ञानार्थः स्वीकृतः वर्तते। कथमेवम् अर्थस्वीकारः अथवा किं स्वारस्यम् अत्र? आम्, आलोचनं नाम ज्ञानम्, अनालोचनं नाम अज्ञानम्, एवं रीत्या। यतोहि निषेधः अस्ति खलु अनालोचनम्, अतः अज्ञानार्थात् इति तत्र सूत्रार्थः कृतः वर्तते। त्यदादिषु उपपदेषु अज्ञानार्थात् दृशेर्धातोः कञ् स्यात्, नाम कञ् इति प्रत्ययः भवति चात् क्विन्, नाम च इत्यपि सूत्रे पठितः वर्तते खलु। तेन तद् क्विन् प्रत्ययस्य स्पृशोनुदुगे क्विन् इत्यस्मात् क्विनः अपि ग्रहणं क्रियते। अतः प्रत्ययद्वयं प्रकृतसूत्रेण भवति इति बुद्धौ स्थापनीयं। कञ् प्रत्यये परतः अस्माभिः अत्र रूपाणि साधनीयानि वर्तन्ते, क्विन् प्रत्यये परतः च अत्र रूपाणि साधनीयानि वर्तन्ते। कञ् परतस्तु नाम कञ्यः वर्तते, तस्य तु क इत्यस्य श्रवणं तत्र भविष्यति। नाम प्रत्ययः यः वर्तते कञ् इति, सः सर्वलोपी न। क्विन् इति तु सर्वलोपी वर्तते, तस्य सर्वात्मना लोपः कथं भवति इति च अस्माभिः पूर्वं पठितमस्ति। सम्यक्। ततः अग्रे कथयति अनालोचने किं तं पश्यति तद्दर्शः, नाम अनालोचने इदमुक्तं, तत् किमर्थम् उक्तं? कथयति तं पश्यति तदर्थः, क्षन्तव्यं, तं पश्यति तदर्शः, क्षन्तव्यं, तद्दर्शः इति न, तद्दर्शः। कथयति कर्मण्यण्, नाम अत्र तम् इति कर्मण्युपपदे दृशधातोः अणप्रत्ययः भवति। यथा कुम्भं करोति इत्यादौ कुम्भकारः तद्वत् प्रकृते। एवं खलु। तद् दृश् अण् धातोः गुणः भवति। दृश् इत्यत्र यः ऋवर्णः वर्तते तस्य गुणः भवति, पुगन्तलघुपदस्य च। एवं खलु। तद् दर्श्
तद्दर्श सुप्रत्यय नाम विभक्तिकार्ये कृते सुप्रत्ययादि कृते तद्दर्शः इति प्रयोगः तत्र सिद्धो भवति। सम्यक् अग्रे कथयति कञ् तु कित्वात् गुणो न स्यात् इति। नाम कञ् परतः तु कित्वात् नाम कञ् यदि अत्रापि कञ् स्यात् तर्हि सः ञित् अस्ति खलु कञ् नैव नैव कित् ञित् अपि अस्ति कित् अपि अस्ति तर्हि एतेन ज्ञायते अस्य अ इत्येव अवशिष्यते इति व्याख्यातुः निरूपणेन अत्र ज्ञायते। कञ् इति कित् अपि वर्तते ञदपि वर्तते अ अवशिष्यते। तथा चेत् गुणः न स्यात् तद्दृशः इत्येव स्यात् गुणः अपेक्षितः। अतः प्रकृते कञ् न भवतु इति एतदर्थम् अनालोचने इत्युक्तम्। नाम आलोचनभिन्नार्थे एव प्रकृते कञ् अपि च क्विन् इत्येतौ प्रत्ययौ त्यगादिषु उपपदेषु अज्ञानार्थात् दृशधातोः भवति अर्थात् अनालोचनार्थात् दृशधातोः भवति इति भावः। आलोचनं च अत्र ज्ञानम् अपेक्षितं तत् ज्ञानं विवक्षितं वर्तते तत्रापि चाक्षुषज्ञानभिन्नज्ञानं यद् वर्तते तस्य च निषेधः उक्तः न ज्ञानम् अज्ञानम्। अतः अज्ञानार्थे गम्यमाने दृशधातोः कञ् प्रत्ययो भवति क्विञ्च भवति इति बुद्धौ स्थापनीयम्। एवं किल। अग्रे कथयति तर्हि एतावता किम् आयातं तादृशशब्दः सिद्धः तदेव कथयन्नस्ति अग्रे। तद् शब्दे उपपदे क्विनी नाम तद् दृश् क्विन् कथयति उपपदसमासे उपपदमतिङ् इति सूत्रम् अग्रे समासेषु पठिष्यते इत्युक्तमेव। सुब्लुकी नाम सुब्लुक् विधीयते तत्र यतोहि विग्रहः कथं क्रियते प्रकृते तं पश्यति इति विग्रहः कर्तव्यः एव स्यात् खलु परन्तु तत्र ज्ञानार्थः नास्ति इति तु स्मर्तव्यम्। एवं किल ज्ञानार्थकत्वं तु नास्ति अज्ञानार्थकत्वम् अथवा तदेव अनालोचनार्थत्वम् एव प्रकृते स्वीकर्तव्यम् इत्यस्ति। तर्हि अनालोचनार्थे नाम अज्ञानार्थे नाम विग्रहः कथं ग्राह्यः इति नोक्तवान् व्याख्याता। एषः साक्षात् स्थितिं दर्शयति। तद्शब्दे क्विनी उपपदसमासे सुब्लुकी तद्दृश इति स्थिते तर्हि क्विन् केन क्रियमाणः वर्तते त्यदादिषु नैव तदादिषु दृशोनालोचने कञ्च आदौ क्विनः पक्षे उदाह्रियमाणं वर्तते कञः पक्षे तु अग्रे उदाहरिष्यते। एवं खलु। अतः यद्यपि विग्रहविषये अग्रे अत्र चर्चा भविष्यति परन्तु आदौ विग्रहः कथम् अत्र कर्तव्यः इति तु न कथयन्नस्ति। एवं किल यद्यपि लक्ष्यम् अस्ति तादृक् तादृग् इति तादृशः प्रसिद्धः शब्दः अस्माभिः व्यवहृतः वर्तते नाम श्रूयते उदाहरणे तादृशः इत्यपि अकारान्तता अपि सिद्ध्यति तद् कञः पक्षे साधयिष्यते क्विनः पक्षे तु तादृक् इति भवति। तर्हि प्रकृतेपि तं पश्यति इति विग्रहः युज्यते वा अथवा प्रकृते सः इव अयं पश्यति
इति वा अत्र अर्थः ग्राह्यः इत्येतस्मिन् विषये चर्चा अग्रे करिष्यते। सद्यः वयम् अत्र विग्रहविचारं त्यक्त्वा उपपदं स्वीकुर्मः। त्यदादिगणे पठितं त्यद् इति शब्दम् उपपदत्वेन स्वीकुर्मः। ततः प्रकृते दृशधातुः यः वर्तते ततः क्विन् प्रत्ययं कुर्मः। सुप् अत्र कश्चन सद्यः भवतु, तद् अं दृश् सु इत्येव भवतु सद्यः। अग्रे कश्चन विशेषः यदि स्यात् द्रक्ष्यामः, नाम अलौकिकविग्रहः एषः। तदनन्तरं तदेव उपपदसमासः। उपपदमतिङ् इत्यनेन सुब्लुकि व्याख्याता कथयन् अस्ति। सुब्लुकि नाम तदेव सुबोधधातु प्रातिपदिकयोः इत्यनेन तद् एतदनन्तरम् अम् इति प्रत्ययः, तस्य लुक् का स्थितिः अवशिष्यते, तद् दृश् इति स्थितिः लभ्यते अस्माकं पुरतः। तद् दृश् इत्यवस्थायां लक्ष्यं किमस्ति, तादृश् इति शकारान्तः शब्दः साधनीयः अस्ति खलु। तर्हि एतावता वयं तद् दृश् इत्यत्र एव प्राप्ताः स्मः। तर्हि तत्र दकारः यः वर्तते तस्य आकारविधायकं सूत्रम् अग्रिमं पठ्यमानं वर्तते। तदनन्तरं सवर्णदीर्घः करिष्यते, तादृश इति रूपं सेत्स्यति, परन्तु ततः पूर्वं तत् सूत्रं पठनीयं। सूत्रं च वर्तते, व्याख्याता अपि इङ्गितं करोति, मूले अपि उक्तम् आसर्वनाम्नः इति। सूत्रे द्वे पदे स्तः। व्याख्याता कथयति आ इति अविभक्तिकनिर्देशः। तत्र प्रथमा अस्ति, परन्तु सा लुप्ता। अविभक्तिकत्वेन अयं निर्देशः सूत्रकारेण कृतः वर्तते। सुपांसुलुकपूर्वसवर्णाच्छयाडाड्याजालः इति तेन लुक् अत्र सुपः वक्तुं शक्यः। छन्दोवत् सूत्राणि भवन्ति इत्यतः। अग्रे कथयति दृग्दृशवतुषु इति सूत्रम् अनुवर्तते। षाष्ठमेव इदमपि सूत्रं, तत्रापि नैव इदं सूत्रं षाष्ठं। त्यदादिषु दिशोनालोचने कञ्च इति तु तार्तीकं नाम तृतीयाध्यायस्थं, तत्र धातोः अधिकारे पठितम्। अस्तु, सर्वनाम्नः इति तु पञ्चम्यन्तं पदं भवति। नैव पञ्चम्यन्तं न, षष्ठ्यन्तं वक्तव्यम्, एवं खलु। यतोहि सूत्रार्थः तथा वर्तते, अथवा अपेक्षा तथा वर्तते। अस्तु, पश्यामः। कथयति तदाह सर्वनाम्न इति। मूले पश्यन्तु, सर्वनाम्नः आकारान्तादेशः स्यात् दृग्दृशवतुषु। आम्, षष्ठ्यन्तम् एव इदं पदं वर्तते, एवं खलु। अतः एव तत्र तन्नाम अलोन्त्यस्य इति परिभाषा आगत्य उपतिष्ठते किल। सर्वनाम्नः आकारान्तः आदेशः स्यात्, नाम सर्वनामशब्दः यः वर्तते तस्य आकारान्तादेशः भवति कदा, दृग्दृशवतुषु इति। दृग् इति यदा परतः भवति, अथवा दृश् इति यदा परतः भवति, अथवा वतु इति यदा परतः भवति तदा, एवं खलु। वतु इति तद् मतु प्रत्ययस्य मकारस्य स्थाने वकारः भवति, तदा तत्र वतु इति लभ्यते। तदस्माभिः विस्तरेण तत्र तद्धितेषु पठिष्यते, एवं खलु। तदस्यास्त्यस्मिन् इति मतुपुमादुपधायाश्च मतोर्वयवादिभ्यः झयः इत्यादि विधीनां परिचयः विस्तरेण अग्रे भविष्यति। तत्र तत्र प्रसङ्गानुरोधेन अस्माभिः एते विधयः पठिताः अपि सन्ति, श्रुताः अपि सन्ति।
आं तर्हि अकारान्तादेशः इत्येव अर्थः कुतः इति चेत् तदुक्तम् अलोन्त्यपरिभाषा लभ्यमिदं नाम अलोन्त्यस्य षष्ठीनिर्दिष्टस्य अन्त्यस्य अलः स्यात् सर्वनाम्नः इति षष्ठी वर्तते अतः अन्त्यस्य अलः आदेशः अत्र भवति इति भावः एवं खलु ततः अग्रे कथयति व्याख्याता दकारस्य आत्वे सवर्णदीर्घः त्रिका स्थितिः आसीत् तद् दृश् एवं खलु दकारस्य आत्वं विहितं त आ दृश् सवर्णदीर्घः च कृतः तादृश् इति सिद्ध्यति इति मूलशब्दः सिद्धः अग्रे कथयति ततः सुबुत्पत्तिः नाम तादृश इति शब्दात् सुपः उत्पत्तिः भवति तादृश सु इति जायते एवं खलु कथयति अग्रे कुत्वस्य असिद्धत्वात् व्रश्चभ्रश्च सृजमृजयजवृहाजच्छांशः इति षः एवं खलु कुत्वं केन अत्र प्राप्यमाणम् अस्ति इति चेत् तदेव प्रक्रियां कथयति व्याख्याता अपि तादृशस् इति स्थिते हल्ङ्यादिलोपे क्विन् प्रत्ययस्य कुः इति कुत्वस्य असिद्धत्वात् एवं खलु व्रश्च इति ष इत्यर्थः व्रश्च व्रश्च सृजमज इत्यादिना ष इति भवति इति भावः कुत्वं न प्रवर्तते इति भावः यतोहि क्विन् प्रत्ययः परतः वर्तते खलु क्विन् यस्मात् विहितः तादृशः च तादृश इति वर्तते तस्य कुत्वं स्यात् तन्नापेक्षितम् अतः अत्र असिद्धत्वात् तद्वार्यते षत्वमेव व्रश्च व्रश्च इत्यनेन भवति इति भावः एवं खलु कथयति तस्येति आं तर्हि एतावता का स्थितिः लब्धा तादृश स नाम श पूर्वं तालव्यः आसीत् अधुना ष इति मूर्धन्यः लब्धः तादृश स एवं खलु कथयति तस्येति मूले पश्यामः तस्य जष्ट्वेन डः इति नाम तादृश इति यः शब्दः वर्तते तत् नाम तादृश इति नाम मूर्धन्यान्तः यः लब्धः वर्तते तत्र विद्यमानः मूर्धन्यः यः षकारः तस्य षकारस्य व्रश्च व्रश्च इत्यादिना सूत्रे नैव तस्य किमुक्तं मूले जष्ट्वेन डः इति नाम अत्र तस्य इति कथयति व्याख्याता व्रश्च इति सम्पन्नस्य षकारस्य इत्यर्थः व्रश्च भ्रश्च इत्यनेन सूत्रेण यः सम्पन्नः षकारः तस्य जष्ट्वेन झलाञ्जषोन्ते इत्यनेन डकारः भवति तर्हि किमायातं तादृड् सम्यक् तस्य कुत्वेन इति मूले उक्तं पश्यन्तु तस्य कुत्वेन गः अधुना अत्र तदेव डकारस्य क्विन् प्रत्ययस्य कुः इति कुत्वेन गकारः इत्यर्थः एवं खलु अतः किमायातं तादृग इति आयातं तादृग् इति तस्य चर्त्वेन इति मूले पश्यन्तु तस्य चर्त्वेन पक्षे कः इति गकारस्य वावसाने इति चर्त्वविकल्पः इत्यर्थः अतः तादृग् इति रूपद्वयं तत्र लभ्यते इति भावः कान्ततया एकं श्रूयते गान्ततया च अपरं श्रूयते प्रथमाविभक्तेः एकवचने इदानीं काचित् विग्रहचर्चा क्रियमाणा अस्ति व्याख्यात्रा पश्यामः तादृक् इति तु लब्धम् अन्यानि च रूपाणि अत्र उक्तानि तानि अपि पश्यामः किं कथयति व्याख्याता इति पश्यामः कथयति सः इव दृश्यते इति न विग्रहः एवं रीत्या अत्र विग्रहः न क्रियते सः इव दृश्यते कुतः कर्तरीकृत् इति कर्तर्येव क्विन् विधानात् क्विन् इति कर्तरी एव विहितः
तत् कर्तरि कृत् इत्यनेन ज्ञायते। कृतः कर्तृर्थे विधीयन्ते। यद्यपि तत्र अपवादाः सन्ति, सामान्येन इदम् उद्घोषणं। विस्तरस्तु कृदन्तप्रकरणे अस्माभिः ज्ञास्यते। एवं किल कथयति। कर्तर्येव क्विन् विधानात् अग्रे कथयति। किन्तु कर्मकर्तरि क्विन् नाम प्रकृते कर्मकर्तरि क्विन् वर्तते। तर्हि कः अर्थः उदाहरणस्य कथयति। सः इव अयं पश्यति इति, नाम यथा सः पश्यति तद्वद् अयं पश्यति। एवं खलु। नाम कर्मरूपं यत् कर्ता, कर्मरूपः यः कर्ता, तादृशे कर्तृर्थे प्रकृते क्विन् वर्तते इति भावः। अथवा कर्ता कर्म भवति क्वचित् प्रकारान्तरेण अथवा सन्दर्भानुरोधेन तत्कर्म कर्ता प्राप्नोति, कर्तृत्वं प्राप्नोति। तद् वयम् अग्रे कर्मकर्तृप्रकरणं, भावकर्मप्रकरणम् इत्यादिषु अग्रे पठिष्यामः विस्तरेण। तर्हि अर्थः कः तदेव कथ्यते। स इव अयं पश्यति अथवा स इव पश्यति। स इत्यनेन तच्छब्दः गृह्यते, पश्यति इत्यनेन दृशधातुः गृह्यते। तयोश्च अग्रे तर्हि स इव अयं पश्यति इति यदि विग्रहः, तर्हि नाम लौकिकविग्रहः, तर्हि अलौकिकविग्रहः अत्र कथं कर्तव्यः। तद् सु, यतः सः इति अत्र उच्यमानः वर्तते खलु। कर्मकर्तृर्थे क्विन् इति उच्यमानम् अस्ति खलु। कर्मकर्तुः च विषये वयं विस्तरेण अग्रे पठिष्यामः इत्युक्तमेव। तर्हि तद् सु दृश् एवं रीत्या अलौकिकविग्रहः अत्र स्वीकार्यः। यदा अस्माकं पूर्वं जिज्ञासा जाता आसीत् कथम् अत्र विग्रहं कुर्मः इति व्याख्यातोः अनुसारं कथयति। ज्ञानविषयो भवति इत्यर्थः। एवं खलु। परन्तु पूर्वं तु अज्ञानार्थे इत्युक्तं खलु, अनालोचने इत्युक्तं खलु। अनालोचना अज्ञानार्थः तत्र गम्यमानः स्यात् इति किल। तर्हि ज्ञानविषयः भवति इति व्याख्यात्रा कथमुच्यमानं वर्तते इति द्रष्टव्यम्। यतोहि सूत्रार्थः उक्तः खलु, त्यदादिषु उपपदेषु अज्ञानार्थात् दृशेः धातोः इति। नाम तर्हि ज्ञानं नाम प्रकृते चाक्षुषमेव विवक्षितं, तद्भिन्नम् अज्ञानम् इति। तर्हि अज्ञानं नाम प्रकृते ज्ञानविषयः भवति इति उच्यते। नाम ज्ञानं नाम तत्र चाक्षुषभिन्नं यज्ञानं वर्तते तादृशज्ञानविषयः भवति इति अर्थं पुरस्कृत्य अत्र सङ्गतिः कर्तव्या इति अहं चिन्तयामि। विशेषं तु भवन्तोऽपि सुधियः चिन्तयिष्यन्ति एव। अग्रे कथयति। दृशेरत्र ज्ञानविषयत्वापत्तिमात्रवृत्तित्वात् अज्ञानार्थता इति त्यदादिषु दृशेः इति सूत्रे भाष्ये स्पष्टम् इति। नाम दृशधातुः अत्र तदेव ज्ञानविषयत्वापत्तिमात्रवृत्तित्वात्। ज्ञानविषयत्वं यद् वर्तते तस्य आपत्तिमात्रवृत्तित्वात्, ज्ञानविषयत्वस्य आपत्तिमात्रवृत्तित्वात् तादृशः अयं धातुः वर्तते यत्र दृशधातुः अत्र केवलः ज्ञानविषयत्वेन प्रयुज्यते। नाम चाक्षुषं ज्ञानम् अत्र न विवक्षितम् इत्येव अत्र समन्वयनं कर्तव्यम्। अतः अज्ञानार्थता
गृह्यते इति भाष्ये अपि उक्तं वर्तते। नाम अयं दृशधातुः प्रकृते ज्ञानविषयत्वापत्तिमात्रवृत्तिः गृहीतः अथवा ज्ञानविषयत्वापत्तिमात्रवृत्तित्वम् अस्मिन् अथवा अस्य दृशधातोः प्रकृते वर्तते। एवं किल। रूढशब्द एव अयम् इत्यन्ये केचन कथयन्ति भोः अयम् अत्र नाम प्रकृतिप्रत्ययविभागपूर्वकम् अर्थनिर्णयः कर्तव्यः इति अपेक्षा नास्ति। अयं रूढशब्दः वर्तते, यथा व्यवह्रियमाणः वर्तते तथा रीत्या यथा परम्परया अस्य प्रयोगः दृश्यमानः वर्तते यस्मिन् अर्थे सामान्यतया तत्सदृशः एवं खलु। एतादृशेषु अर्थेषु यथा अस्य भानं भवति तद्वदेव एतं रूढतया स्वीकुर्वन्तु। प्रकृतिप्रत्ययविभागपूर्वकम् अत्र बलात् अर्थकल्पनं कर्तव्यम् इति अपेक्षितं नास्ति इत्येवं मास्तु। अतः इति केचन कथयन्ति, अन्ये कथयन्ति, परन्तु प्रामाण्यं पुरस्कृत्य तु अज्ञानार्थत्वं तदेव दृशधातोः पुरस्कृत्य ततः परमेव अस्माभिः प्रकृते क्विन् इत्यादिकं दृशधातोः विधातुं शक्यं। प्रयोगस्तु प्रसिद्धः अस्माभिः स्वकीयव्यवहारे व्यवह्रियते चापि। एवं किल। यत्तु इदमुक्तं भाष्ये नाम ज्ञानविषयत्वापत्तिमात्रवृत्तित्वात् अज्ञानार्थता अस्याः पङ्क्तेः समन्वयनाय इत्थमेव अहमत्र यते अथवा उत्सहे विशेषस्तु भाष्ये एव द्रष्टव्यः। तन्नाम तत्र भिन्नज्ञानविषयत्वापत्तिमात्रवृत्तित्वात् अज्ञानार्थता एव अत्र ग्राह्या। नाम चाक्षुषज्ञानभिन्नं यज्ञानं तज्ज्ञानं तच्च यतोहि सूत्रेऽपि अनालोचनमिति साक्षात् उक्तं खलु। नाम लौचनिकं ज्ञानं लोचनीयं ज्ञानं तन्न भवेत्, तद्भिन्नं ज्ञानं तद्भवेत्। तदेव च शब्दात् अत्र गृहीतं वर्तते इति किञ्चित् अहं भाष्यपङ्क्तेः स्वारस्यम् अवगन्तुं यतमानः अस्मि। विशेषस्तु अत्र भाष्यमेव द्रष्टव्यं, तद्व्याख्यानानि च द्रष्टव्यानि। एवं खलु। तत्र तत्त्वबोधिनीकारेणापि अत्र कश्चन विमर्शः क्रियमाणः वर्तते। सामान्येन एकवारं पश्यामः। कथयति, पश्यन्तु तत्र अधः अनालोचने किं प्रथमायामेव पङ्क्तौ कथयति, तं पश्यतीति तद्दर्शः कर्मण्यण् तादृशादयस्तु रूढिशब्दत्वात् असताप्यवयवार्थेन व्युत्पाद्यन्ते। असता अपि अवयवार्थेन न सता असता अपि अवयवार्थत्वेन व्युत्पाद्यन्ते। नाम तदेव एते शब्दाः रूढिशब्दत्वात् नाम रूढः वर्तन्ते। अतः अत्र विशिष्टः अर्थः नाम यः प्रकृतेः अथवा प्रत्ययात् निर्गच्छति एवं खलु। असतापि अवयवार्थेन नाम प्रकृतिः एकः अवयवः भवति, प्रत्ययः एकः अवयवः भवति तस्य शब्दस्य, तेषां यः अर्थः वर्तते तम् अर्थम् अस्वीकृत्यापि व्युत्पाद्यन्ते। अत एव अज्ञानार्थात् दृशेः इति सङ्गच्छते। नाम अज्ञानार्थात् दृशेः इति वचनम् अतः एव सङ्गच्छते। यदि तत्र कश्चन प्रकृतिप्रत्यय अर्थः स्वीकृतः तर्हि तु ज्ञानार्थः तत्र भवत्येव खलु। अतः वस्तुतः तत्त्वबोधिनीकारः अत्र रहस्यविमोचनं कुर्वन्नस्ति। कथयति, भाष्ये तु कर्मकर्तरी व्युत्पत्तिः दर्शिता।
नाम भाष्यत्र व्युत्पत्तिः काचित् दर्शिता वर्तते, सा च अस्माभिः बालमनोरमायामपि पठिता, व्याख्याता च किं कथयन्नस्ति तदपि पश्यामः। तम् इव इमं पश्यति जनाः स इवायं पश्यति। एवं रीत्या कर्मकर्तरि तत्र व्युत्पत्तिः दर्शिता वर्तते। कथयति ज्ञानविषयो भवति इत्यर्थात् अज्ञानार्थादिति तु सङ्गच्छते। तत्र दृशेर्ज्ञानविषयत्वापत्तिमात्रवृत्तित्वेपि विषयीकरणावृत्तित्वात् इति। नाम तदेव भाष्यं पुरस्कृत्य एव तत्र व्युत्पत्तिः दर्श्यते, परन्तु तदेव वस्तुतः प्रकृते भाष्यस्य अपि स्वारस्यं गृहीतवद्भिः विद्वद्भिः नाम एते तादृशादयः रूढिशब्दत्वात् असता अपि अवयवार्थेन व्युत्पाद्यन्ते कथञ्चित्। नाम तत्र कश्चन व्युत्पत्तिगतः अर्थः उच्यते, यद्यपि रूढाः एते इत्येव तत्र इत्यपि तत्र उच्यते, इत्येव उच्यते इति न कथयामि, यतोहि सद्यः अत्र व्याख्याद्वये अपि यावद् विवरणम् उपलभ्यमानं वर्तते तेन तु भाष्ये व्युत्पत्तिः दर्शिता वर्तते, सः इव अयं पश्यति तादृग् एवं रीत्या अर्थः अत्र ध्वनितः वर्तते भाष्यं पुरस्कृत्य। तत्त्वबोधिन्याञ्च कर्मकर्तृत्वस्य विषये किञ्चित् अत्र स्पष्टीकरणं कृतं वर्तते। तम् एव इमं पश्यन्ति जनाः। अस्मिन् वाक्ये तच्छब्दनिरूपितः जनः वर्तते कर्म, एवं खलु। सः इव अयं पश्यति, अत्र तच्छब्दनिरूपितः वर्तते कर्ता, अयञ्च कर्मकर्ता वर्तते प्रकृते। अतः कर्मकर्तरि प्रकृते व्युत्पत्तिः भाष्ये दृश्यमाना वर्तते। तद् अस्माभिः नाम सोऽपि अर्थः अस्माभिः अत्र स्वीकर्तव्यः स्यादेव। तदेव उक्तमेव, विस्तरेण तु वयं नाम कर्मकर्तुः ज्ञानानन्तरं भाष्यस्य स्वारस्यम् अत्र स्पष्टीकर्तुं शक्ष्यामः। तद्विषये च अग्रे अनुपदमेव अग्रिमप्रकरणेषु वक्ष्यते, विस्तरेण चर्चा भविष्यति। भावकर्मप्रकरणे वा अथवा तत्रैव कर्मकर्तुः च विषये वा अग्रे वयं विस्तरेण द्रक्ष्यामः। एवं खलु इति सद्यः अत्र एतावता विवेचनेन अलम्। तर्हि रूपाणि कथं लब्धानि? तादृक् इति मूले द्विवचनस्य रूपमपि दत्तं वर्तते। तादृशौ अत्र निमित्ताभावात् तदेव षत्वं कुत्वादिकञ्च न भवति। षत्वं जष्ट्वं षत्वजष्ट्व कुत्वचर्त्वादयः न भवन्ति। अतः शकारः तथैव श्रूयते, तादृशौ। सम्यक्। बहुवचने तादृशः, तर्हि सम्बोधने कथं? हे तादृक्, हे तादृग्, हे तादृशौ, हे तादृशः, एवं सम्बोधने रूपम्। समीचीनं। द्वितीया तादृशं, तादृशौ, तादृशः। तृतीया तादृशा, तादृग्भ्यां। भ्यामि परतः षत्वादिभ्यः निमित्तं लभ्यते। अतः षत्वजष्ट्वकुत्वचर्त्वादयः, चर्त्वं तु न स्यात्, परन्तु षत्वजष्ट्वकुत्वादिकम् अत्र अस्माभिः द्रष्टव्यं, यथा योग्यं, यथा यथा निमित्तानि प्राप्यन्ते तथा तथा। तादृग्भ्यां तादृग्भिः चतुर्थी, तादृशे तादृग्भ्यां तादृग्भ्यः पञ्चमी, तादृशः तादृग्भ्यां तादृग्भ्यः षष्ठी, तादृशः तादृशोः तादृशां सप्तमी, तादृशी तादृशोः तादृक्षु। एवं तादृक्षु इत्यत्र तदेव कुत्वा षत्वं जष्ट्वं कुत्वम् एवं खलु। ततः कषयोः नाम षत्वं पश्चात् षत्वं नाम द्वितीयं षत्वं नाम आदेशप्रत्ययोः इति। तादृक्षु इति रूपं लभ्यते सप्तमी विभक्तेः बहुवचने।
सम्यक्। इमानि रूपाणि तु दृष्टानि। अधुना केचन सैद्धान्तिकाः विशेषाः अत्र सन्ति उच्यमानाः, ते अपि द्रष्टव्याः। कथयति व्याख्याता, अथ अत्र कैयटादिमतं दूषयति इति। एवं किल? कैयटादिभिः किञ्चन मतम् अत्र अस्मिन् विषये उपस्थापितं वर्तते, तस्य दूषणं करोति। नाम तथा भवति यदि निष्ठापत्तिः भवितुम् अर्हति अथवा भवति इति कथयति। कैयटादिमतं दूषयति षत्वापवादत्वादिति इति इङ्गितं करोति। मूले पश्यामः एकवारं पङ्क्तिमग्रे। षत्वापवादत्वात् कुत्वेन खकारः इति हरदत्तादिमते तु चर्त्वाभावपक्षे ख एव श्रूयेत न तु गः जस्त्वं प्रति कुत्वस्य असिद्धत्वात्। एषा पङ्क्तिः क्रमशः अस्माकं कृते बोधयिष्यते व्याख्यात्रा, अतः वयं क्रमशः एव अग्रे गच्छामः। एवं खलु? कैयटमतं किं वर्तते, हरदत्तमतं च किं वर्तते, नाम द्वयोः समानमेव मतं। कदाचित् कैयटं नाम मिथः कैयटम् अनुसृत्य हरदत्तेन तत्र स एव सिद्धान्तः युक्तः दृष्टः इति कृत्वा प्रतिपादितः स्यात्। परन्तु किं मतं साक्षात् लिखितमेव वर्तते मूले, षत्वापवादत्वात् कुत्वेन खकारः। षत्वं सामान्यतया अत्र वदामि, ततः व्याख्यायाम् अवतरिष्यामः। षत्वं केन विधीयते? व्रश्च भ्रश्च सृज्मृजि इत्यादिना। अस्माभिः किमुक्तं? कुत्वस्य असिद्धत्वात् व्रश्च भ्रश्च इति प्रवर्तते। एवं किल? असिद्धत्वं च पूर्वत्र असिद्धम् इत्यनेन। परन्तु कैयटादयः कथयन्ति षत्वापवादत्वेन कुत्वेन खकारः। षत्वस्य अपवादः अयं वर्तते। कः? क्विन् प्रत्ययस्य कुः। एवं खलु? तेन यदि कुत्वं प्रवृत्तं तर्हि तदेव बाह्यप्रयत्नादिसाम्यात् प्रकृते खकारः स्यात्। तादृक् इति। वस्तुतः खकारे सति तादृक् इति इष्टं रूपद्वयमपि लभ्यते वा अथवा न लभ्यते? न लभ्यते इत्येव दीक्षितस्य प्रतिपादनं वर्तते। परन्तु आदौ इतोपि सूक्ष्मतया अस्माभिः कैयटादिमतविषये व्याख्यातुः विवेचनपूर्वकमपि पठनीयम् अस्ति। सम्यक्। अतः किं कथयति अग्रे तत् पश्यामः। कथयति यद्यदि इति न स्यात्, यद्यपि इति स्यात्। आम्, यद्यपि इत्येव अस्ति। यतोहि अग्रिमवाक्ये तथापि इति आरम्भः कृतः वर्तते। यदि भवतां टीकायां शुद्धं तर्हि क्लेशो नास्ति, यदि न तर्हि तत्र कश्चन परिष्कारः अस्माभिः कर्तव्यः। सम्यक् कथयति। यद्यपि दधृगञ्चु युजिकृञ्चुषु अप्राप्ते अपि व्रश्चादिषत्वे। एवं खलु? तत्र व्रश्च इत्यादिभिः षत्वं न प्राप्यते। क्व? दधृगञ्चु युजिकृञ्चु नाम दधृक् शब्दः अञ्चु इति वा युज् इति वा कृञ्च इति वा तत्र अप्राप्तेऽपि व्रश्चादिषत्वे क्विन् प्रत्ययस्य कुः इति कुत्वम् आरभ्यते। एवं खलु? युङ् इत्यत्र कृङ् इत्यत्र एवं खलु? प्रत्यङ् अमूयङ् इत्यादिषु च अस्माभिः तत्र
कुत्वं दृष्टं खलु क्विन् प्रत्ययस्य कुः इति। तत्र तु इत्थम् अस्माभिः न क्वापि उक्तं यत् व्रश्च इत्यादिना अदृशत्वं प्राप्तं भवति, अतः क्विन् प्रत्ययस्य कुः इति आरभ्यते इति नास्ति। तत्र अप्राप्ते सत्यपि क्विन् प्रत्ययस्य कुः इति कुत्वम् आरभ्यते कथयति। तथापि क्विपैव सिद्धे, क्विपा एव सिद्धे स्पृशोनुदुके क्विन् त्यदादिषु दृशोनालोचने कञ्च इति क्विन् विधानं क्विन् प्रत्ययस्य कुः इति कुत्वार्थं क्रियमाणम् एवं खलु। इति आभ्यां सूत्राभ्यां यद्यपि स्पृशोनुदुके क्विन् इति सूत्रम् एतावता न पठितं, परन्तु ततः अनुवर्तनं तु क्विनः स्वीकृतम् अस्माभिः त्यदादिषु दृशोनालोचने कञ्च इत्यत्र इति सूत्रार्थम्। सम्यक् एवं खलु। तथापि क्विपा एव सिद्धे नाम इति आभ्यां सूत्राभ्यां क्विन् विधानं यद् कृतं तदेव कथने अस्ति। क्विन् प्रत्ययस्य कुः इति कुत्वार्थं क्रियमाणम्। कुत्वं भवतु एतदर्थं प्रकृते क्विन् इति क्रियमाणं वर्तते। सम्यक्। घृतस्पृक् तादृक्, घृतस्पृक् इत्यत्र मूलशब्दः घृतस्पृश् पठिष्यते अग्रे। तादृक् इत्यत्र मूलशब्दः तादृश पठितं च कथयति। इत्यादिषु अप्रवृत्तौ नाम एतादृशेषु तस्य प्रवृत्तिः न स्यात्। अप्रवृत्तौ निरवकाशमेव स्यात्, नाम तस्य अवकाशः न स्यात्। कस्य? क्विन् प्रत्ययस्य कुः इत्येतस्य। एवं खलु। तस्य वा अथवा यः विहितः क्विन् इत्येतस्य वा, परन्तु कुत्वार्थं क्रियमाणं किं? तत्र क्विन् विधानम्। आमामां क्विन् विधानविषये, क्विन् विधानमेव सत्यं, सम्बन्धः ज्ञेयः। यतोहि तथापि इत्यतः या पङ्क्तिः आरब्धा तदेव कथयति। तथापि क्विपा एव सिद्धे दिशो स्पृशोनुदुके क्विन् त्यदादिषु दिशोनालोचने कञ्च इति क्विन् विधानं क्विन् प्रत्ययस्य कुः इति कुत्वार्थं क्रियमाणं। किं विधानं? क्विन् विधानं, न तु षत्वं। क्विन् विषये उच्यमानं वर्तते। क्रियमाणं घृतस्पृक् तादृक् इत्यादिषु अप्रवृत्तौ। अत्र यदि क्विन् विधानं न स्यात्, तस्य अप्रवृत्तिः यदि स्यात्, निरवकाशमेव स्यात्। क्विन् विधानं यद् वर्तते तस्य क्वापि अवकाशः न स्यात्। एवं किल कथयति। अतस्तद्विषये कुत्वस्य फलतः षत्वापवादत्वम् इति भावः। अतः क्विनः विषये कुत्वस्य फलतः नाम तदेव कुत्वं तत्र भवेत्, तदर्थं क्विन् विहितः वर्तते। अतः षत्वापवादत्वं नाम षत्वस्य अपवादत्वेन प्रकृते कुत्वम् उपतिष्ठेत। यदर्थञ्च क्विन् अत्र विहितः वर्तते। एवं खलु इति भावः। कस्य भावः? मूले यदुक्तं किं? षत्वापवादत्वात् कुत्वेन, एतावतः विषयस्य व्याख्यानं कृतमस्ति सद्यः अत्र। कथयति क्विन् विधानं क्विन् प्रत्ययस्य कुः इति कुत्वार्थमेव इति स्पृशोनुदुके क्विन् इति सूत्रे भाष्ये स्पष्टं प्रमाणमपि अस्ति तत्र। कैयटादयः एवमेव न वदन्ति। एवं खलु। इतः च अग्रे एतं पक्षं पुनः संस्मरन्तः नाम कैयटहरदत्तादिमतं पुनः स्मृत्वा अग्रे अत्र आदौ पूर्णतया वयं तयोः मतं ज्ञास्यामः। तदनन्तरं दीक्षितस्य का दृष्टिः तां दृष्टिमपि अत्र परिशीलयिष्यामः, पठिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते। मङ्गलं कुर्मः। तत्र
आम् अस्तु। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र अस्माकं क्रमे हलन्तपुल्लिङ्गप्रकरणस्यास्य नवषष्टितमः पाठः अथवा ऊनसप्ततितमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।